श्री संस्कृतं आम्लम् द्राक्षाफलम् एकः शृगालः एकः शृगालः वनं गच्छति वनं गच्छति पिपासा तस्य भुक्षा पिपासा तस्य भुक्षा दीपाशयम् भुक्षया च वनं गच्छति सः वनं गच्छति सः वनं गच्छति तत्र गच्छति किमपि न लभते हितोकि गच्छति किमपि न लभते श्रांतः जायते खिन्नः जायते सः श्रांतः जायते खिन्नः जायते किञ्च करोति सः किञ्च करोति वामतः पश्यति दक्षिणतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति स्वेदः जायते तृषा जायते तस्य स्वेदः जायते तृषा जायते किञ्च पश्यति सः किञ्च पश्यति पश्यति द्राक्षालता सः पश्यति द्राक्षाफलम् उपरि उपरि लतासु दृश्यते च तत्फलम् उपरि उपरि लतासु दृश्यते च तत्फलम् अनुक्षणं तन्मुखे रसः जायते किञ्च करोति सः किञ्च करोति एकवारं उत्पतति द्विवारं उत्पतति त्रिवारं उत्पतति पुनः पुनः उत्पतति पुनः पुनः उत्पतति स्वेदः जायते तस्य श्रमः जायते स्वेदः जायते तस्य जायते किं कथयति सः किं कथयति आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् इत्येवं कथयति पलायते इत्येवं कथयति पलायते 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 पलायते